श्रीमद्रामायण सुन्दरकाण्ड 19 सर्गः कृच्छ्रगतसीतोपमाः। तस्मिन्नेव ततः काले राजपुत्री त्वनिन्दिता रूपयौवनसम्पन्नं भूषणोत्तमभूषितं ततो दृष्ट्वैव वैदेही रावणं राक्षसाधिपं प्रावेपतवरारोहा प्रवाते कदली यथा आच्छाद्योदरमूरुभ्यां बाहुभ्यां च पयोधरौ उपविष्टा विशालाक्षी रुदन्ती वरवर्णिनी दशग्रीवस्तु वैदेहीं रक्षितां राक्षसीगणैः ददर्श सीतां दुःखार्तां नावं सन्नामिवार्णवे असंवृतायमासीनां धरण्यां संशितव्रतां छिन्नां प्रपतितां भूमौ शाखामिव वनस्पतेः मलमण्डनदिग्धाङ्गीं मण्डनार्हाममण्डितां मृणालीपङ्कदिग्देवा विभाति न विभाति च समीपं राजसिंहस्य रामस्य विदितात्मनः सङ्कल्पहयसंयुक्तैः यान्तीमिव मनोरथैः शुष्यन्तीं रुदतीमेकां ध्यानशोकपरायणां दुःखस्यान्तमपश्यन्तीं रामां राममनुव्रतां वेष्टमानां तथा विष्टां पन्नगेन्द्रवधूमिव धूप्यमानां ग्रहेणेव रोहिणीं धूमकेतुना वृत्तशीलकुले जातामाचारवति धार्मिके पुनः संस्कारमापन्नां जातामिव च दुष्कले अभूततेनापवादेना कीर्तिं निपतितामिव आम्नाया नामयोगेन विद्यां प्रशिथिलामिव सन्नामिव महाकीर्तिं श्रद्धामिव विमानितां प्रज्ञामिव परीक्षीणामाशां प्रतिहतामिव आयतीमिव विध्वस्ताम् आज्ञां प्रतिहतामिव दीप्तामिव दिशं काले पूजामपहृतामिव पद्मिनीमिव विध्वस्तां हतशूरां च मोमिव प्रभामिव तमोध्वस्तामुपक्षीणामिवापगां वेदीमिव परामृष्टां शान्तमग्निशिखामिव पौर्णमासीमिव निशां राहुग्रस्तेन्दुमण्डलाम् उत्कृष्टपर्णकमलां वित्रासितविहङ्गमां हस्तिहस्तापरामृष्टामाकुलां पद्मिनीमिव पतिशोकातुरां शुष्कां नदीं विस्रावितामिव परया मृजयाहीनां कृष्णपक्षनिशामिव सुकुमारीं सुजाताङ्गीं रत्नगर्भगृहोचितां तप्यमानामिवोष्णेन मृणालीमचिरोधृतां गृहीतामालितां स्तम्भे यूथपेनाविनाकृतां निःश्वसन्तीं सुदुःखार्तां गजराजवधूमिव एकया दीर्घया वेण्या शोभमानामयत्नतः नीलया निरदापाये नवनराज्यामहीमिव उपवासेन शोकेन ध्यानेन च भयेन च परीक्षीणां कृशां दीनाम् अल्पाहारं तपोधनाम् आयाचमानां दुःखार्तां प्राञ्जलिं देवतामिव भावेन रघुमुख्यस्य दशग्रीवपराभवम् समीक्षमाणां रुदतीमनिन्दितां सुपक्ष्मतां रायतशुक्ललोचनाम् अनोव्रतां राममतीव मैथिलीं प्रलोभयामास वधाय रावणः। तत्सदिति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये 24 संहितायां सुन्दरकाण्डे कृच्छ्रगतसीतोपमा नाम 19 सर्गः। अथ 20 सर्गः प्रणयप्रार्थना। सतां प्रतिव्रतां दीनां निरानन्दां तपस्विनीं
साकारैर्मधुरैर्वाक्यैः न दर्शयत रावणः मां दृष्ट्वा नागनासोरो गुहमानास्तनोदरम् अदर्शामिवात्मानं भयं नेतुं त्वमिच्छसि कामेव त्वां विशालाक्षी बहुमन्यस्व मां प्रिये सर्वाङ्गगुणसम्पन्ने सर्वलोकमनोहरे नेह केचिन्मनुष्या वा राक्षसाः कामरूपिणः व्यपसर्पतु ते सीते भयं मत्तः समुत्थितं स्वधर्मो रक्षसां भीरो सर्वथैव न संशयः गमनं वा परस्त्रीणां हरणं सम्प्रमथ्य वा एवं चैतदकामां तु न त्वां स्रक्ष्यामि मैथिली कामं कामः शरीरे मे यथा कामं प्रवर्तताम् देवि नेहाभयं कार्यं मयि विश्वसिहि प्रिये प्रणयस्व च तत्त्वेन मैवं भूशोकलालसा एकवेणीधरा शय्या ध्यानं मलिनमम्बरम् अस्तानेऽप्युपवासश्च नैतान्योपयिकानि ते विचित्राणि च माल्यानि चन्दनान्यगरोणि च विविधानि च वासांसि दिव्यान्याभरणानि च महार्हाणि च पानानि शयनान्यासनानि च गीतं नृत्तं च वाद्यं च लभमां प्राप्य मैथिली श्रीरत्नमसि मैवं भोः कुरु गात्रेषु भूषणं मां प्राप्य हि कथं नो स्यात् स्वमनर्हां सुविग्रहे इदं ते चारु सञ्जातं यौवनं ह्यति वर्तते यदतीतं पुनर्नैति स्रोतः शीघ्रमपामि वा तां कृतोपरतो मन्ये रूपकर्ता स विश्वसृट् न हि रूपोपमा त्वन्या तवास्ति शुभदर्शने तां समासाद्य वैदेही रूपयौवनशालिनीं कः पुमानातिवर्तेता साक्षादपि पितामहः यद्यत् पश्यामि ते गात्रं शीतांशु सदृशानने तस्मिंस्तस्मिन् पृथुश्रोणि चक्षुर्मम निबध्यते भव मैथिली भार्या मे मोहमेनं विसर्जय बह्वीनामुत्तमस्त्रीणां मामग्राममहशी भव लोकेभ्यो यानि रत्नानि सम्प्रमथ्याहृतानि वै तानि मे भीरु सर्वाणि राज्यं चैतदहं च ते विजित्या पृथिवीं सर्वां नानानगरमालिनीं जनकाया प्रदास्यामि तव हेतोर्विलासिनी नेह पश्यामि लोकेऽन्यं यो मे प्रतिबलो भवेत् पश्य मे समहद्वीर्यम् अप्रतिद्वन्द्वमाहवे असकृत्संयुगे भग्ना मया विमृदि तद्वजाः अशक्ताः प्रत्यनीकेषु स्थातुं मम सुरासुराः इच्छया क्रियतामद्या प्रतिकर्म तवोत्तमं सप्रभाण्यां वसज्जं तां तवाङ्गे भूषणानि च साधु पश्यामि ते रूपं संयुक्तं प्रतिकर्माभिसंयुक्ता दाक्षिण्येनावरानने भुङ्क्ष भोगान् यथा कामं पिब भीरुरमस्व च यथेष्टं च प्रयच्छन्त्वं पृथिवीं वा धनानि च रमस्व मयि विस्रब्धा द्रष्टुमाज्ञापयस्व च मत्प्रसादाल्ललां त्यांश्च ललान्तां बान्धवास्तव रुद्धिं ममानुपश्यत्वं श्रियं भद्रे यशश्च मे किं करिष्यसि रामेण सुभगे चिरवाससा निक्षिप्तविजयो रामो गतश्रीर्वनगोचरः व्रतीस्तण्डिलशायी चाशङ्के जीवति वानव न हि वैदेहि रामस्त्वां द्रष्टुं वाप्युपलप्स्यते परो बलाकैरसिकैः असितैः मेघैर्ज्योत्स्नामिवावृतां न चापि मम हस्तात् त्वां प्राप्तुमर्हति राघवः हिरण्यकशिपुः कीर्तिम् इन्द्रहस्तगतामिव
चारुस्मिते चारुदती चारुनेत्रे विलासिनी मनोहरसि मे भीरो सुपर्णः पन्नगं यथा क्लिष्टकौशेयवसनां तन्वीमप्यनलं कृतां त्वां दृष्ट्वा स्वेषु दारेषु रतिं नोपलभाम्यहम् अन्तःपुरनिवासिन्यः स्त्रियः सर्वगुणान्विताः यावत्यो मम सर्वासाम् ऐश्वर्यं कुरु जानकी मम ह्यसितकेशान्ते त्रैलोक्यप्रवरा स्त्रियः तास्त्वां परिचरिष्यन्ति श्रियमप्सरसो यथा यानि वैश्रवणे शुभ्रो रत्नानि च धनानि च तानि लोकांश शुश्रोणि मां च भुङ्क्ष्वा यथा सुखम् न रामस्तपसा देवी न बलेन विक्रमैः स धनेन मया तुल्यस्तेजसा यशसापि वा पिब विहर रामस्वभुङ्क्ष भोगान् धननिचयं प्रदिशामि मेदिनीं च मयि लललने यथा सुखं त्वं त्वयि च समेत्य ललन्तु बान्धवास्ते कुसुममिततरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि कनकविमलहारभूषिताङ्गी विहरमया सह भीरुकाननानि। ओं तत्सदिति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे प्रणयप्रार्थना नाम 20 सर्गः। अत 21 सर्गः। रावणतृणीकरणम्। तस्य तद्वचनं श्रुत्वा सीता रौद्रस्य रक्षसः आर्तादीनस्वरादीनं प्रत्युवाचा शनैर्वचः दुःखार्ता रुदती सीता वेपमाना तपस्विनी चिन्तयन्ती वरारोहा पतिमेवापतिव्रता तृणमन्तरतः कृत्वा प्रत्युवाचा शुचिस्मिता निवर्तयामनो मत्तः स्वजने क्रियतां मनः न मां प्रार्थयितुं युक्तं सुसिद्धिमव पापकृतम् अकार्यं न मया कार्यं मेकपत्न्या विगर्हितां कुलं सम्प्राप्तया पुण्यं कुले महति जातया एवमुक्त्वा तु वैदेही रावणं त्वं यशस्विनी राक्षसं पृष्ठतः कृत्वा भूयो वचनमब्रवीत् नाहमौपैकी भार्या परभार्या सती तव साधो धर्ममवेक्षस्व साधु साधुव्रतं चर यथा तव तथान्येषां दारारक्ष्या निशाचर आत्मानामुपमां कृत्वा स्वेषु दारेषु रम्यता अतुष्टं स्वेषु दारेषु चपलं चलितेन्द्रियं नयन्ति निकृतिप्रज्ञं परदारः पराभवं यः सन्तो न वां सन्ति सतो वा नानुवर्तसे तथा हि विपरीता ते बुद्धिराचारवर्जिता वचो मिथ्या प्रणीतात्मा पथ्यमुक्तं विचक्षणैः राक्षसानामभावाय त्वं वा न प्रतिपद्यसे अकृतात्मानमासाद्या राजानामनये रतं समृद्धानि विनश्यन्ति राष्ट्राणि नगराणि च तथेयं त्वां समासाद्या लङ्कारत्नौघसङ्कुल अपराधात्तवैकस्या न चिराद्विनशिष्यति स्वकृतैर्हन्यमानस्या रावणा दीर्घदर्शिनः अभिनन्दति भूतानि विनाशे पापकर्मणः एवं त्वां पापकर्माणं वक्षन्ति निकृता जनाः दृष्टै त्वद्वसनं प्राप्तो रौद्र इत्येव हर्षिताः शक्या लोभयितुं नाहम् ऐश्वर्येण धनेन वा अनन्या राघवेणाहं भास्करेण प्रभा यथा उपधाया भुजं तस्या लोकनाथस्य सत्कृतं कथं नामोपध्यास्यामि भुजमन्यस्य कस्यचित् अहमौपायिकी भार्या तस्यैवा वसुधापतेः व्रतस्नातस्य विप्रस्या विद्येवा विदितात्मनः साधु रावण रामेण मां समानय दुःखितां वने वासितया सार्धं करेण्वेवा गजाधिपं मित्रामौपयिकं कर्तुं रामस्थानं परीप्सता
वधं चानिच्छता घोरं त्वयासौ पुरुषशभः विदितः स हि धर्मज्ञः शरणागतवत्सलः तेन मैत्री भवतु ते यदि जीवितुमिच्छसि प्रसादयस्व त्वं चैनं शरणागतवत्सलं मां चास्मे प्रयतो भूत्वा निर्यातयितुमर्हसि एवं हि ते भवेत् स्वस्ति सम्प्रदाय रघुत्तमे अन्यथा त्वं हि कुर्वाणो वधं प्राप्स्यसि रावण वर्जयेद्वज्रमुत्सृष्टं वर्जयेदन्तकश्चिरं तद्विधं तु न संक्रुद्धो लोकनाथः स राघवः रामस्यादनुशब्दं श्रोष्यसि त्वं महास्वनं शताक्रतो विसृष्टस्या निर्घोषामाशनेरिव इह शीघ्रं सुपर्वाणो ज्वलितास्या इवोरगाः इषवो निपतिष्यन्ति रामलक्ष्मणलक्षणाः रक्षांसि परिनिघ्नन्तः पुर्यामास्य समन्ततः असम्पातं करिष्यन्ति पतन्तः कङ्कवाससः राक्षसेन्द्रमहासर्पान् स रामा गरुडो महान् उद्धरिष्यति वेगेन वैनतेय इवोरगान् अपनेष्यति मां भर्ता त्वत्तः शीघ्रमरिन्दमः असुरेभ्यः श्रियं दीप्तां विष्णुस्त्रीभिरिव क्रमैः जनस्थाने हतस्थाने निहते रक्षसाम्बले अशक्तेन त्वया रक्षः कृतमेधसाधु वै आश्रमं तु तयोः शून्यं प्रविश्य नरसिंहयोः गोचरं गरयोर्भ्रात्रोरपनीता त्वयाधम न हि गन्धमुपाघ्राय रामलक्ष्मणयोस्त्वया शक्यं सन्दर्शने स्थातुं शुना शार्दूलयोरिव तस्य ते विग्रहे ताभ्यां युगग्रहणमस्थिरं वृत्रस्येवेन्द्रबाहोभ्यां बाहोरेकस्य निग्रहः क्षिप्रं तव सनाथो मे रामः सौमित्रिणा सह तोयमल्पमिवादित्यः प्राणानादस्य ते शरैः गिरिं कुबेरस्य गतोऽथवालयं सभां गतो वा वर्णस्य राज्ञः असंशयं दाशरथेर्न मोक्षसे महाद्रुमः कालहतोशनेरिव। ओं तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे रावणतृणीकरणं नाम 19 सर्गः। अथ 22 सर्गः। मासद्वयवधिकरणम्। सीतया वचनं श्रुत्वा परुषं राक्षसाधिपः प्रत्युवाच ततः सीतां विप्रियं प्रियदर्शनां यथा यथा सान्त्वयिता वश्यः स्त्रीणां तथा तथा यथा यथा प्रियं भक्ता परिभूतस्तथा सन्नियच्छति मे क्रोधं त्वयि कामः समुत्थितः द्रवतोर्मार्गमासाद्य हयानिव सुसारथिः वामः कामो मनुष्याणां यस्मिन् किल निबध्यते जने तस्मिन् स्तनुक्रोशः स्नेहश्च किल जायते एतस्मात् कारणान् न त्वां घातयामीव रानने वधार्हामवमानार्हां मिथ्या प्रव्रजिते रतां परुषाणीव वाक्यानि यानि यानि ब्रवीषि मां तेषु वधो योक्तास्तव मैथिलीदारुणः एवमुक्त्वा तु वैदेहीं रावणो राक्षसाधिपः क्रोधः संरम्भसंयुक्तः सीतामुत्तरमब्रवीत् द्वौ मासौ रक्षितव्यो मे यो वधिस्ते मया कृतः ततः शयनमारोह मम त्वं वरवर्णिनि द्याभ्यामूर्ध्वं तु मासाभ्यां भर्तारं मामनिच्छतीं मम त्वां प्रातराशार्थम् आलम्भन्ते महासने तां तर्ज्यमानां सम्प्रेक्ष्य राक्षसेन्द्रेण जानकीं देवगन्धर्वकन्यास्ता विषेदुर्विपुलेक्षणाः ओष्ठप्राकारैरपरा वक्त्रैर्नेत्रैस्तथा पराः सीतामाश्वासयामासुस्तर्जितां तेन रक्षसा
ताभिराश्वासिता सीता रावणं राक्षसाधिपम् उवाचात्मा हितं वाक्यं प्रवृत्तशौण्डिर्यगर्वितं नूनं नाते जनः कश्चिदस्ति निःश्रेयसे स्थितः निवारयति यो न त्वां कर्मणोऽस्माद्विगर्हितान् मां हि धर्मात्मनः पत्नीं शचीमिव शचीपतेः त्वदन्यस्त्रिषु लोकेषु प्रार्थयेन्मनसापि कः राक्षसाधमरामस्या भार्याममिततेजसः उक्तवानसि यत्पापं क्व गतस्तस्य मोक्षसे यथा दृप्तश्च मातङ्गः शतश्चासहितो वने तथा द्विरदवद्रामम् अस्त्वं नीचा शशवत् स्मृतः स त्वमिक्ष्वाकुनाथं वै क्षिपन्निह न लज्जसे चक्षोर्विषयं तस्या न तावदुपगच्छसि इमे ते नयने क्रूरे विरूपे कृष्णपिङ्गले क्षितो न पतिते कस्मान्मम नार्या निरीक्षतः तस्य धर्मात्मनः पत्नीं स्नुषां दशरथस्य च कथं व्याहरतो मां तेन जिह्वा व्यवशीर्यते असन्देशात्तु रामस्य तपसश्चानुपालनात् न त्वं कुर्मीदशग्रीवा भस्मर्हतेजसा नापहर्तुमहं शक्या तस्य रामस्य धीमतः विधिस्तवावधार्थाय विहितो नात्र संशयः शूरेण धनदभ्रात्रा बलैः समुदितेन च अपोह्य रामं कस्माद्धीदार चौर्यं त्वया कृतं सीतया वचनं श्रुत्वा रावणो राक्षसाधिपः विवृत्या नयने क्रूरे जानकीमन्ववैक्षत नीलजीमूतसङ्काशो महाभुजशिरोधरः सिंहासत्त्वगतिः श्रीमान् दीप्तजिह्वाग्रलोचनः मुकुटप्रांशोश्चित्रमाल्यानुलेपनः रक्तमाल्याम्बरधरास्तप्ताङ्गदविभूषणः श्रोणिसूत्रेण महता मेचकेन सुसंवृतः अमृतोत्पादनद्देन भुजगेनेव मन्दरः द्वाभ्यां सा परिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभे चलसङ्काशः शृङ्गाभ्यामिव मन्दरः तरुणादित्यवर्णाभ्यां कुण्डलाभ्यां विभूषितः रक्तपुल्लवपुष्पाभ्यामशोकाभ्यामिवाचलः सकल्पवृक्षप्रतिमो वसन्त इव मूर्तिमान् श्मशानचैत्यप्रतिमो भूषितोऽपि भयङ्करः अवेक्षमाणो वैदेहीं कोपसंरक्तलोचनः उवाचा रावणः सीतां भुजङ्ग इव निःश्वसन् अनयेनाभिसम्पन्नम् अर्थहीनमनुव्रते नाशयाम्यहमद्य त्वां सूर्यः सन्ध्यामिवौजसा इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्धिदेहा ततः सर्वा राक्षसी घोरदर्शनाः एकाक्षीमेककर्णाञ्च कर्णप्रावरणां तथा गोकर्णीं हस्तकर्णीं च लम्बकर्णीमकर्णिकां हस्तिपाद्याश्वपाद्यौ च गोपदीं पादचूलिकाम् एकाक्षिमेकपादिं च पृथुपादीमपादिकाम् अतिमात्रा शिरोग्रीवम् अतिमात्रा कुचोदरीम् अतिमात्रास्य नेत्राञ्च दीर्घजिह्वामजिह्वकाम् अनासिकां सिंहमुखीं गोमुखीं सूकरीमुखीं यथा मद्वशगा सीता क्षिप्रं भवति जानकी तथा कुरुत राक्षस्यः सर्वाः क्षिप्रं समेत्य च प्रतिलोमानुलोमैश्च सामदानादिभेदनैः आवर्जयत वैदेहीं दण्डस्योद्यमनेन च इति प्रतिसमादित्य राक्षसेन्द्रः पुनः पुनः काममन्युपरीतात्मा जानकीं पर्यतर्जयत् उपगम्या ततः क्षिप्रं राक्षसी धान्यमालिनी परिष्वज्यादशग्रीवम् इदं वचनमब्रवीत् मया क्रीडा महाराजा सीतया किं तवानया
विवर्णया कृपणया मानुष्या राक्षसेश्वर नो नमस्यामः राजान दिव्यान् भोगसत्तमान् विदधात्यामरः श्रेष्ठं स्तवा बाहुबलार्जितान् अकामां कामयानस्य शरीरामुपतप्यते इच्छन्तीं कामयानस्य प्रीतिर्भवति शोभना एवमुक्तस्तु राक्षस्या समुत्क्षिप्तस्ततो बली प्रहसन्मेघसङ्काशो राक्षसस्य न विन्यवर्तत प्रस्थितः स दशग्रीवः कम्पयन्निव मेदिनीं ज्वलद्भास्करवर्णाभं प्रविवेशानिवेशनं देवगन्धर्वकन्याश्च नागकन्याश्च सर्वतः परिवार्या दशग्रीवं विविशुस्तद्गृहोत्तमं समैथिलीं धर्मपरामवस्थितां प्रवेशमापमानां परिभृत्स्य रावणः विहाय सीतां मदनेन मोहितः स्वमेव वेश्म प्रविवेश भास्वरम् समैथिलीं धर्मपरामवस्थितां प्रवेपमानां परिभृत्स्य रावणः विहाय सीतां मदनेन मोहितः स्वमेव वेश्म प्रविवेश भास्वरम्। ओं तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे मासद्वयवधिकरणं नाम 12 सर्गः। तत्रयोविंशः सर्गः राक्षसी प्ररोचनम् इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्दिश्य च ततः सर्वा राक्षसीर्निर्जगामः निष्क्रान्ते राक्षसेन्द्रे तु पुनरन्तःपुरं गते राक्षस्यो भीमरूपास्ताः सीतां समभिदुद्रुवुः ततः सीतामुपागम्य राक्षसस्य क्रोधमूर्छिताः परं परुषया वाचा वैदेहीमिदमब्रुवन् पौलस्त्यस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्या त्वं सीतेन बहु मन्यसे ततस्त्वेका जटा नामा राक्षसी वाक्यमब्रवीत् आमन्त्र्या क्रोधतां राक्षी सीतां करतलोदरीं प्रजापतीनां षण्णां तु चतुर्थो यः प्रजापतिः मानसो ब्रह्मणः पुत्रः पुलस्त्या इति विश्रुतः पुलस्तस्य तु तेजस्वी महर्षिर्मानसः सुतः नाम्ना सा विश्रवा नामा प्रजापतिसमप्रभः तस्य पुत्रो विशालाक्षी रावणः शत्रुरावणः तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि मयोक्तं चारु सर्वाङ्गी वाक्यं किं नानुमन्यसे ततो हरिजटा नामा राक्षसी वाक्यमब्रवीत् विवर्त्यानयने कोपान्मार्जारसदृशेक्षणा येन देवस्त्रयस्त्रिंशद्देवराजश्च निर्जिताः तस्यं त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि ततस्तु प्रघना नामा राक्षसी क्रोधमूर्छिता भर्त्सयन्ती तदा घोरमिदं वचनमब्रवीत् वीर्योत्सिक्तस्य शूरस्य सङ्ग्रामेष्वनिवर्तिनः बलिनो वीर्ययुक्तस्य भार्या त्वं किं न लिप्स्यसे प्रियां बहुमतां भार्यां त्यक्त्वा राजा महाबलः सर्वासां च महाभागां त्वामुपैष्यति रावणः समृद्धं श्रीसहस्रेण नानारत्नोपशोभितम् अन्तःपुरं समृत्सृज्य त्वामुपैष्यति रावणः अन्या तु विकटा नामा राक्षसी वाक्यमब्रवीत् असकृद्धेव युद्धे नानागन्धर्वदानवाः निर्जिताः समरे येन सते पार्श्वमुपागतः तस्य सर्वा समृद्धस्य रावणस्य महात्मनः किमद्य राक्षसेन्द्रस्य भार्या त्वं नेच्छसेधमे ततस्तो दुर्मुखी नामा राक्षसी वाक्यमब्रवीत् यस्य सूर्यो न तपति भीतो यस्य च मारुतः न वाति चासितापाङ्गी किं त्वं तस्य न तिष्ठसि पुष्पवृष्टिं च तरवो मुमुचुर्यस्य वै विभयात् शैलाश्च शुभ्रुः पानीयं जलदाश्चायदेच्छति तस्या नैऋतराजस्य राजस्य भामिनी
किं त्वं कुरुषे बुद्धिं भार्यास्ते रावणस्य हि साधु ते तत्त्वतो देवी कथितं साधुभामिनि गृहाणा सुस्मिते वाक्यम् अन्यथा न भविष्यति। ओम तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे राक्षसी प्ररोचनं नाम 13 सर्गः।